अथ विंशः सर्गः। रामचापविसृष्टेन शरेणान्तकरेण तम् दृष्ट्वा विनिहतम् भूमौ तारा ताराधिपानना सा समासाद्य भर्तारम् पर्यश्वजत भामिनी। विषुणाभिहतम् दृष्ट्वा वालिनम् कुञ्जरोपमम् वानरम् पर्वतेन्द्राभम् शोकसन्तप्तमानसा तारा तरुमिवोन्मूलम् पर्यदेवयतातुरा रणे दारुणविक्रान्तप्रवीरप्लवताम् वरा। किमिदानीम् पुरोभागामद्यत्वम् नाभिभाषसे उत्तिष्ठ हरिशार्दूल भजस्व शयनोत्तमम्। नैवम् विधास्ये रते हि भूमौ नृपति सत्तमाः अतीव खलु ते कान्ता वसुधा वसुधाधिपा। गतासुरपिताम् गात्रैर्माम् विहाय विषेवसे व्यक्तमद्यत्वया वीरधर्मतः सम्प्रवर्तता। किष्किन्धेव पुरी रम्या स्वर्गमार्गे विनिर्मिता यान्यस्माभिस्त्वया सार्धम् वनेषु मधुगन्धिषु विहृतानि त्वया काले तेषामुपरमः कृतः। निरानन्दा निराशाहम् निमग्ना शोकसागरे त्वयि पञ्चत्वमापन्ने महायूथपयूथपे। हृदयम् सुस्थितम् मह्यम् दृष्ट्वा निपतितम् भुवि यन्न शोकाभिसन्तप्तम् स्फुटतेऽद्य सहस्रधा। सुग्रीवस्य त्वया भार्या हृता स च विवासितः यत्तत्तस्य त्वया व्युष्टिः प्राप्तेयम् प्लवगाधिपा। निःश्रेयसपरामोहा त्वया चाहम् विगर्हिता यैषा ब्रुवम् हितम् वाक्यम् वानरेन्द्रहितैषिणी। रूपयौवनदृप्तानाम् दक्षिणानाम् च मानदा नूनमप्सरसामार्य चित्तानि प्रमथिष्यसि। कालो निःसंशयो नूनम् जीवितान्तकरस्तव बलाद्येनावपन्नोऽसि सुग्रीवस्यावशो वशम्। अस्थाने वालिनम् हत्वा युध्यमानम् परेण च न सन्तप्यति काकुत्स्थः कृत्वा कर्म सुगर्हितम्। वैधव्यम् शोकसन्तापम् कृपणा कृपणा सती अदुःखोपजिता पूर्वम् वर्तयिष्याम्यनाथवत्। लालितश्चाङ्गदो वीरः सुकुमारः सुखोचितः वत्स्यते कामवस्थाम् मे पितृव्ये क्रोधमूर्च्छिते। कुरुष्व पितरम् पुत्र सुदृष्टम् धर्मवत्सलम् दुर्लभम् दर्शनम् तस्य तव वत्स भविष्यति। समाश्वासय पुत्रम् त्वम् सन्देशम् सन्दिशस्व मे। मूर्ध्नि चैनम् समाघ्राय प्रवासम् प्रस्थितो ह्यसि। रामेण हि महत्कर्म कृतम् त्वामभिनिघ्नता आनृण्यम् तु गतम् तस्य सुग्रीवस्य प्रतिश्रवे। सकामो भव सुग्रीवरुमान् त्वम् प्रतिपत्स्यसे। भुङ्क्ष्व राज्यमनुद्विग्नः शस्तो भ्राता रिपुस्तव। किम् मामेवम् प्रलपतीम् प्रियाम् त्वम् नाभिभाषसे। इमाः पश्य वरा बह्व्यो भार्यास्ते वानरेश्वर। तस्या विलपितम् श्रुत्वा वानर्यः सर्वतश्च ताः परिगृह्याङ्गदम् दीना दुःखार्ताः प्रतिचुक्रुषुः। किमङ्गदम् साङ्गदवीरबाहो विहाय यातोऽसि चिरम् प्रवासम्। न युक्तमेवम् गुणसन्निकृष्टम् विहाय पुत्रम् प्रियचारुवेषम्। यद्यप्रियम् किञ्चिदसम्प्रधार्य कृतम् मया स्यात्तव दीर्घबाहो। क्षमस्व मे तद्धरिवंशनाथ व्रजामि मूर्ध्ना तव वीरपादौ। तथा तु तारा करुणम् रुदन्ती भर्तुः समीपे सह वानरीभिः। व्यवस्यत प्रायमनिन्द्यवर्णा उपोपवेष्टुम् भुवि यत्र वाली। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे विंशः सर्गः।